Hi everyone, my name is Shraddha. My YouTube channel name is Shraddha Creation. Please subscribe my channel. वन्दामि कुन्तुवरञ्च मल्ली वन्दे मुनिसुवननविजनं च वन्दामि विठलेमि वासन्तवर्धमानं च एवं मया विधुवा वियुरयमलापैर्जगमरणा चौबीसम्पि चिरवरातितैरामे पश्यन्तु नित्यवन्द्यमय्या जे योगसौतमासिता आरोग्यबोधिलाभं समायुरनुपमबिन्दु चन्देषु निर्मलया आयुषेषु अयमपयासया सागरगम्भीरा सिद्धा सिद्धिममति सन्तु सिद्धा सिद्धिममति सन्तु अयन्तानं भगवन्तानं ऐरानं चित्रयानं सरिसुतानं पुरिसुतमानं पुरिसशिरानं पुरीशवरपुण्डरीयानं पुरीशवरगन्धर्वीनं लोकोत्तमानं लोकनमानं लोकयानं लोकैवानं लोकजयानं अभयदयानं चकुदयानं भक्तदयानं शरणदयानं जीवदयानं भोविदयानं धम्मदयानं धम्मविद्यानं धम्मनायकानं धम्मसारीनं धम्मवरचारुरन्त चक्रवर्तीनं दीर्घोत्तानं शरणदैवतानं अपरिवर्तनानं दंसानाधरानं विहट्टचौमानं जिनानं जाव्यानं दिन्नानं तार्यानं बुद्धानं मोर्यानं बुद्धानं मोहिरानं सवनुनं सवदक्षिणं शिवमयद मरुवमनन्त अकय मौभावा मौरणिति सिद्धिगैनां देवतानं सम्पत्तानं नमो ज्ञानं जीवयानं नमो ज्ञानं हरिहन्तानं भगवन्तानं हैरानं तीर्थैरानं सैसबुदानं पुरिसुतमानं पुरिसशिरानं पुरीशवरपुण्डरीयानं पुरीशवरगन्धर्वीनं लोकोत्तमानं लोकनानं लोकयानं लोकैवानं लोकजयानं अभयदयानं चक्षुदयानं मग्गदयानं शरणदयानं जीवदयानं भोविदयानं धम्मदयानं धर्मेशयानं धम्मनायकानं धम्मसारीनं धम्मवरचारुरन्त चक्रवर्तीनं दीर्घोत्तानं शरणदैवतानं अपरिवर्तनानं दंसनाधरानं विहट्टचौमानं जिनानं जाव्यानं दिन्नानं तार्यानं बुद्धानं मोर्यानं बुद्धानं मोर्यानं सवनुनं सवदक्षिणं शिव